गुरुभ्यो नमः हरिः ॐद्रप्रश्नः ॐ ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवहुतोतहिशवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुतते नमः जात इषः शिवतमा शिवम् बभूव ते धनुः शिवा शरौ या जातवत जानो रुद्रमृडजा जाते रुद्रशिवातनोरघोरापापकाशिनी तया नस्तनु पापकाशिनी शन्तमया गिरिशन्ताभि चाकशीः यामि शृङ्गिरिशन्त हस्ते शिवाङ्गिरित्रताङ्कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसात्त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदक्ष्मगुंसुमनासत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषत् अहीगश्च सर्वाः जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्र अरुणमुत बभ्रः सुमङ्गलः ये चै मा गुम्वृत्रा अभितो दिक्षुश्रिताः सहस्रशो ईमहे असौ यवसर्पतिनीलग्रीवो विलोहितः हुतैनङ्गोपा अदृशन्नदृशन्नुदहार्यः हुतैनं विश्वाभूतानि नमो नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषेः अथोजे अस्य सत्त्वा नो हन्तेभ्योऽकरन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ध्याम् याश्च ते हस्त हि शवः भगवो अवतत्य भगवोऽव अवतत्यधनुस्त्वगुंसहस्राक्षशते शुधे विशीरयशल्यानाम् मुखा शिवो नः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव अभुरस्य निषङ्गतिः या ते हेतृमीढुष्टमहस्ते बभूव ते धनुः परिभुजा नमस्ते अस्त्वायुधा जानातताय उभाभ्यामुतते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान्वृणक्त्व विश्वतः अथो य इषुभिस्तवा रे अस्मन्निधेहितम् नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवायत्र्यम्बकायत्रिपुरान्तकायत्रिकाग्निकालाय कालाग्निरुद्राय काला नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतजेन भो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो भो नमः सस्पिन्दराज पतीनां पदजे नमो नमो बभ्रुषायविव्याधिनेन्नानां पतये नमो, नमो नमो, ना नमो, नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्ये जगताम् पतये नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्यायवनानाम् पतये नमो नमो रोहिताय स्थपतजे वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तजे वरिमस्कृतायौषदीनां पतजे नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतजे नमो नमः कृत्स्नवीताय यथावते सत्त्वनां पतये नमः नमः सहवानाजनुव्याधिन आव्याधिनीनां वदजे नमो नमः कपुभाज निषङ्गिणेस्तेनाम्बते नमो नमो निषङ्गिण रिषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचैरवे परिचराजारण्यानाम् पतये नमो नमः स्रकाविभ्यो मुष्णताम् पतये नमो नमो, सिमद्भ्यो नक्तन्तरद्भ्यः प्रकृन्तानाम् पतये नमो नम उष्णीषिणे व्यदिचराजकुलुञ्चानाम्बदजे नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आगच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रगृंहतीभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेःभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुन्दिष्टेभ्यो निषादेभ्यश्च भो नमो नमः इषकृद्भ्यो धन्मकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो, वो नमो नमःभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेजसे च नमो वृद्धाय च संवृध्वने च नम अग्रिजाय च प्रथमाय च च नम आशवे चाजिराज च नमः शीघ्रजाय च शीभ्याय च नम ऊर्म्याय चा वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च घनिष्ठाय च नमः पूर्वजा च परजाय च नमो मध्यमाज चापगल्भाय च नमो जघन्याय च बुद्धिराज च नमः सोभ्याय च प्रतिसर््याय च नमो जाम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमश्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे च वे च युधिने च नमस्वायुधाय च सुधन्वने च नमसृत्याय च पथ्याय च नमः नमःकाट्याय च नीप्याय च नमःसोऽत्याय च सदस्याय च नमो नाद्याय च वैशन्ता च च नमःकोऽप्याय चा वट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय चातप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीजसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च नमः पार्याय चाभार्याय च नमःप्रतरणाय चोत्तरणाय च नम आतार्याय चालात्याय च नमः षष्ट्याय च फेन्याय च नमसिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिनाय च क्षयणाय च नमः कपर्दिने च पुलस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमःकाट्याय च गह्वरेष्ठाय च नमो ह्रदैराय च निभेष्प्याय च नमः पाकुंसव्याय च न जस्याय च नमः च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च जा, सूर्म्याय च नमः पर्ण्याय च <ना> पर्णशत्याय च च नमोपगुरमाणाय जा जा चाभिघ्नते च चा नम आखिदते च प्रखिदते च नमो वःख्यधिकेभ्यो देवानाकुम्हृदयेभ्यो नमो विक्षीणतेभ्य नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः मी वत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभैर्मारोमो येषाम् किञ्च नाम मत् याते रुद्रशिवातनोः शिवा, शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तजानो जानो मृडजीवसेः इमागुम् रुद्राय तवसे कपर्तिनेः प्रभरामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे मृडानो रुद्रो नमसा विधेमते यच्छन् चजाश्च मनुराज च पिता तदश्यामतवरुद्रप्रणीतौ मा नो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानो, मानो नो वधेः पितरम् मोत मातरम् प्रजामानस्तनुवो रुद्ररीरिशः मानस्तो केतन जेमानः आयुषि मानो गोशुमानो अश्वे शुरीरिषः वीरान्मानो रुद्रभामित बधीरह विश्वन्तो नमसा विधेमते आरात्ते गोघ्नवुतपूरुषघ्ने क्षजद्वीराजसुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म मृगन्न भीममुपहत्ममुग्रम् अन्यन्ते अस्मन्निव सेनाः परिणो रुद्रस्य हेतुर्वृणत्वपरि द्वेषस्य दुर्मतिरघाजोः अवस्थिरामघवद्भ्यस्तनष्वमीभ्यस्तोकायतनजाज मृडजा मीढुष्टमशिवतमशिवो नः परमे वृक्ष आजुधन्निधा जकृत्तिम् नाकम् विकिरिदविलोहित नमस्ते अस्तु भगवः दास्ते सहस्रगम् हेतजोऽन्यमस्मन्निव ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानः पराचीना मुखाकृधी सहस्राणि सहस्रशोजे रुद्रा अधिभूम्याः तेषाकुंसहस्रजोधने वधन्मानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगुम् रुद्रा उपश्रिताः ते वृक्षेषु सस्मिन् जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु विपतोदनान् ये पथाम् पथिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सृपावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषा कुंसहस्रजोदने वधन्वानि तन्मसी नमो रुद्रेभ्यो जे पृथिव्याञ येऽन्तरिक्षे दिविजे दिविजयशामन्नं वात वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोऽचीर्दशोऽर्ध्वास्तेभ्य नमस्ते न मृडयन्तु तेजन्विष्मायश्च न त्वेष्टितम् वाजम्भे दधामि त्र्यम्बकै यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यो रुद्रो अग्नव्यो अप्सुजवोषधीषजो रुद्र विश्वा भुवनविवेशतस्मै रुद्राजनमोऽस्तु तमुष्टहिजस्विषः सुधन्वायो विश्वस्य क्षयति भेषदस्य यक्ष्वा महेसौ मनसा जरुद्रन्नमोभिर्देवमसुरन्धुमस्य अजम्मे मे हस्तो भगवानजम् मे भगवत्तरः अयं मे विश्वभेषयम् शिवाभिमर्शनः एते सहस्रमजुतम् पाशा मृत्यो मृत्याजहन्तवे तान्यज्ञस्य माजया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व सदा शिवो ॐ शान्तिः शान्तिः शान्तिः